ऋषि दैवी गायत्री छन्दः परमात्मा देवता प्राणायामे विनियोगः ॐ भूः भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् मा पूज्योतिरसोऽमृतं ब्रह्म भूद्भवस्वरो शुभाभ्यां शुभे शोभनेऽभ्युदे मुहूर्ते श्रीमहाविष्णोराज्ञया प्रवर्तमानस्याज्य ब्रह्मणः तृतीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोर्दक्षिणदिग्भागे श्रीवेङ्कटाचलस्योत्तरदेशे कृष्णाकावेरी मध्यदेशे भगवतालये कल्याणमण्डपे अस्मिन् वर्तमानं व्यावहारिकचान्द्रमानेन प्रभवादि षष्टिसंवत्सराणां मध्ये क्रोधिनाम संवत्सरे उत्तरायणे ग्रीष्मऋतौ आषाढमासे शुक्लपक्षे पंचमी तिथि वासरः वासरस्तु सौम्यवासरे मखानक्षत्रे शुभयोग शुभनक्षत्र शुभमुहूर्त एवं गुणविशेषण विशिष्टायां मस्यां शुभदिनौ अस्य देवदेवस्य भगवतो नारायणस्य श्रियपतेः पुरुषोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य परव्यूह विभव अंतर्यामी अर्चास्वरूपरूपधारिणः विष्णुपुरुषसच्चाच्युतानिरुद्धनामधेयस्य श्रीभूनीलासमेतस्य कल्याण वेंकटेश्वर स्वामिनमुद्दिश्य कल्याण वेंकटेश्वर स्वामिन प्रीत्यर्थं लोककल्याणार्थं त्रिदिनाद्वर साक्षात्कार वैभवोत्सवाख्यं च कर्मणि प्रथमेहनि प्रातःकाले विशेष स्नपनाख्यं च कर्मणि सर्वोपकरण शुद्ध्यर्थं वृद्ध्यर्थं शान्त्यर्थं अभ्युदयार्थं च सद्भिर्महाजनैः सह सुपुण्याहंकरिष्यन्नादौ निर्विघ्नेन परिसमाप्यर्थं विश्वक्सेनाराधनं करिष्ये तदंग कलशाराधनं करिष्ये अपोविरुन्धन् प्रतिपादयिष्ये गृणोमि सत्तागं सुजनगं सुशर्मा तेभ्यो न इन्द्रस्य विदोद विष्णुर्विश्वे देवा मुञ्जन्त मरुतस्वस्त्या ॐ वरुणमावाहयां प्रचेसमावाहयामि रक्ताम्बरदमावाहयामि यादस्पतिमावाहयामि वरुणस्य इदमासनं वरुणाय नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि वरुणाय नमः औपचारिकस्नानं समर्पयामि प्लोतवस्त्रोत्तरीयाभरणाद्यलङ्कारादि सर्वोपचारान् समर्पयामि वरुणाय नमः प्रचेतसे नमः रक्ताम्बरधराय नमः यादस्पतये नमः नानाविधपरिमलपत्रपुष्पाक्षराणि समर्पयामि वरुणाय नमः दिव्यश्रीचन्दनमालेपयामि वरुणाय नमः परिमलधूपमाघ्रापयामि वरुणाय नमः प्रत्यक्षदीपं दर्शयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि वरुणाय नमः फलोपहारं निवेदयामि पानीयं समर्पयामि आचमनीयं समर्पयामि वरुणाय नमः ताम्बूलादि सर्वोपचारान् समर्पयामि सुधीश्वराय विद्महे पाशहस्ताय धीमहि तन्नो वरुणः प्रचोदयात् वरुणाय नमः सर्वोपचारान् समर्पयामि आदौ निर्विघ्नेन प्रसमाप्यर्थं विश्वक्सेनाराधनं करिष्ये विश्वक्सेनं सकलविबुध प्रौढसैन्यादिनादं मुद्राचक्रे करतलयुगे सैकदण्डौ दुदानौ मेघश्यामं सुवर्णमकुटं पीतवस्त्रं शुभाङ्गं ध्यायेद्देवं विजयधनुजं सोत्रवत्या समेतं पद्माकारमण्डले ॐ विश्वक्सेनमावाहयामि शान्तमावाहयामि हरमावाहयामि अमितमावाहयामि ज्ञानपायनमावाहयामि दक्षिणे सूत्रवतीमावाहयामि जयामावाहयामि यं ब्रह्मं सूत्रवती दयासहित श्री विश्वक्सेनाय नमः इदमासनं विश्वक्सेनाय नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि औपचारिकस्नानं समर्पयामि गन्धमालेपयामि पुष्पाणि समर्पयामि परिमलधूपमाग्रापयामि दीपं दर्शयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि फलोपहारं निवेदयामि पानीयं समर्पयामि ताम्बूलं समर्पयामि कर्पूरनीराजनं दर्शयामि विश्वक्सेन स्मृतो राजा भगवान् सर्वकर्मणः नान्यमुपासीत कर्मणां विघ्नशान्तये आरम्भे कर्मणां पुष्टिं विघ्नानां परिसमाप्ययात् सपरिवारस्य विश्वक्सेनस्य पूजनौ अनयाध्यानावाहनादि त्रयोदशोपचार पूजया भगवान् सूत्रवती जया सहित श्री विश्वक्सेन सुप्रीत सुप्रसन्नो वरदो भूत्वा
उत्तरे शुभकर्मण्य विघ्नमस्तु भवद्भिरनुज्ञातः सुपुण्यं पुण्याहं वाचयिष्ये सुपुण्याहं करोमि स्वस्ति सुप्रोक्षितम् प्रजापतिप्रियतां शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्तु जीतयः वर्धन्तां शुभानि शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्तु जीतयः वर्धन्तां शुभानि शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्तु जीतयः वर्धन्तां शुभानि देवा अवन्तु नो यतो विष्णुर्विचक्रमे सप्तधामभिः विष्णुर्विचक्रमे त्रेधानि ददे पदम् त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः धारयन् विष्णोः कर्माणि पश्यत यतो व्रतानि पस्पसे तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः तद्विप्रासो विपन्यवो जागृवांसः समिन्धते द्रविणोदाद्रविणहस्तुरस्य द्रविणोदासनरस्य प्रियं द्रविणोदा वीरवते दिशन्ना द्रविणोदारा भद्रं कर्णे विष्णुयाम देवाः भद्रं पश्येमाक्षभिर्यत्राङ्गेतुष्टवागुं सस्तनो बिर्विषेम देवहितं यदायो तमिन्न शरदो अन्ति देवायत्तानश्चक्राजरसन्दनूना पुत्रासो यत्र पितरो भवन्ति मानो मज्जारी ऋषिता इर्गन्तो ज्योरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवादितिः पञ्चजनादितिर्जातमदितिर्जनित्वं यत्पुण्यन्नक्षत्रं तद्वत्कुर्वीदोपव्युषो सूर्य उदयति नक्षत्रन्नैति तत्र सूर्यो गच्छेत् तत्र जघन्यं पश्येत् कुर्वेत यत्कारी स्यात् ॐ भूः अद्य मया पूर्वोक्तये मङ्गलविशेषणविशिष्टायाम् अस्यां शुभदिनौ अस्य देवदेवस्य अखिलहेय प्रत्यनीककल्याणगुणाकरस्य वाप्तसमस्तकामस्य श्रीभूनीलासमेतस्य कल्याणवेङ्कटेश्वरस्वामिमुद्दिश्य कल्याणवेङ्कटेश्वरस्वामिनः प्रीत्यर्थं लोककल्याणार्थं क्रियमाण वैखानस भगवच्छास्त्रोक्तमार्गेण त्रिदिनाद्वर साक्षात्कार वैभवोत्सवाख्यञ्च कर्मणि विशेषस्नपनाख्यञ्च कर्मणि सर्वोपकरण सुच्चद्धं पुण्याहं भवन्तो भ्रवन्तु पुण्याहं कर्मणोऽस्तु पुण्याहं भवन्तो भ्रवन्तु पुण्याहं कर्मणोऽस्तु पुण्याहं भवन्तो भ्रवन्तु पुण्याहं कर्मणोऽस्तु स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति न पूषा विश्ववेदाः साक्षो अरिष्टनेमि स्वस्ति न बृहस्पतिर्ददातु अद्य मया पूर्वोक्तये वङ्गुणविशेषणविशिष्टायाम् अस्यां सुवदौ अस्य देवदेवस्य भगवतो नारायणस्य श्रियपतेः पुरुषोत्तमस्य अखिलाण्डकोटिब्रह्माण्डनायकस्य विष्णुपुरुषसच्च अच्युत अनिरुद्धनामधेयस्य परव्यूहविभवान्तर्याम्यच्चास्वरूपरूपधारिणः श्रीभूनीलासमेतस्य कल्याणवेङ्कटेश्वरस्वामिमुद्दिश्य कल्याणवेङ्कटेश्वरस्वामिनः प्रीत्यर्थं वैखानस भगवच्छास्त्रोक्तमार्गेण त्रिदिनाद्वर साक्षात्कार वैभवोत्सवाख्यञ्च कर्मणि प्रथमेहनि प्रातःकाले विशेषस्नपनाख्यञ्च कर्मणि सर्वोपकरणसुच्चद्धं पुण्याहं स्वस्तिं भवन्तो भ्रवन्तु कर्मणे स्वस्ति स्वस्तिं भवन्तो भ्रवन्तु कर्मणे स्वस्ति स्वस्तिं भवन्तो भ्रवन्तु कर्मणे स्वस्ति आत्महव्ये नमसोपसद्या मित्रं देवं मित्रधेयन्नोऽस्तु अनुराधान् अभिषावर्धयन्तः जीवेम शरदः सवीराः ॐ भोः अद्य मया पूर्वोक्तये वङ्गुणविशेषणविशिष्टायाम् अस्यां शुभतिथौ अस्य देवदेवस्य भगवतो नारायणस्य श्रियपतेः पुरुषोत्तमस्य अखिलाण्डकोटिब्रह्माण्डनायकस्य श्रीभूनीलासमेतस्य कल्याणवेङ्कटेश्वरस्वामिनमुद्दिश्य कल्याणवेङ्कटेश्वरस्वामिनः प्रीत्यर्थं लोककल्याणार्थं वैखानस भगवच्छास्त्रोक्तमार्गेण क्रियमाण त्रिदिनाद्वर साक्षात्कार वैभवोत्सवाख्यञ्च कर्मणि प्रथमेहनि प्रातःकाले विशेषस्नपनाख्यञ्च कर्मणि सर्वोपकरणसुच्चद्धं पुण्याहं वृद्धिं भवन्तो भ्रवन्तो वृद्धिं भवन्तो भ्रवन्तो वृद्धिं भवन्तो भ्रवन्तो वृद्धिः समृद्धिः पुण्याहं समृद्धिः आपोष्टामयोपवस्थानभूप्येतदातना हेरणाय चक्षसे शिवतमोरसस्तस्य भाजयते हनः सतीरिव मातरः मामभो यस्य क्षयाय जन्मदा आपो जनयथा जनः देवाः पवित्रेण
ఆత్మానం పునతే సదా సదారేణ అవమాన్య పునంతుమా సత్యం పవిత్రము శతోధ్యామగుం హిరణ్మయో బ్రహ్మవిదో వయం భూతం బ్రహ్మ పునీమహే సునీతి సహమా పునాతో సోమస్వశ్చా వరుణः సమీచ్య రాజా ప్రభునా విపునాతుమా వేదామోర్జయంచా పునాతో రావృణీమహే ఆగం యజ్ఞాయ యజ్ఞవతయే దైవీ స్వస్తిరస్తు ఊర్ధ్వం జగాదో ऋतुजो मार्जयन्तां दक्षिणायां दिशमासाः पितरो मार्जयन्तां प्रतीच्यां दिशि गृहाः पशवो मार्जयन्तां प्रतीच्यां दिश्यापमोषधयो वनस्पतयो मार्जयन्ताम् ऊर्ध्वायां दिशि यज्ञः संवत्सरो यज्ञपतिर्मार्जयन्तामदोधराधरेन्नागे भ्यो मार्जयन्तां मनोरणीयान् महतो महीयानात्मा गुहायान् निहितोऽस्य जन्तो नमकृतं पश्यति वीतशोको धातु प्रसादाः महिमानमीशौ वरुणाय नमः विश्वक्सेनाय नमः पुनः पाद्यर्घ्याचमनीयं समर्पयामि वरुणाय नमः विश्वक्सेनाय नमः सर्वोपचारान् समर्पयामि यथा सुखं यथा स्थानं प्रवेशयामि शोभनार्थं क्षेमाय पुनरागमनाय च ॐ भोः जमया पूर्वोक्तये वङ्गणविशेषनिष्ठायामस्यां सुवदौ अस्य देवदेवस्य भगवतो नारायणस्य श्रियपदे पुरुषोत्तमस्य श्रीभूनीलासमेतस्य कल्याणवेङ्कटेश्वरस्वामिनः साक्षात्कारवैभवोत्सवाख्यञ्चकर्मणि प्रथमदिने प्रातःकाले विशेषस्तपनाख्यञ्चकर्मणि तदङ्गद्रव्याराधनं च करिष्ये शुचिवोहव्यामृतस्तुतीनागं दुदिगम्मिनो मेत्तरगं दुदिभ्यः ऋतेन दत्यमनुसापायन्तु जन्मान स्तुतियप्पावका अग्निमीले पुरोहितं यज्ञस्य मधुरुग्वेदमावाहयामि सिन्धो देवीरभिष्टय आपो भवन्तु भीतये क्षीरे अदर्भवेदमावाहयामि ॐ विषेत्वोर्चेत्वा वाजवस्तो वाजवन्तदेवो वत्सविता पयतु श्रेष्ठतमाय दत्नि यजुर्वेदमावाहयामि गन्धद्वारान्तुरादर्शान् नित्यपुष्टाङ्करीचिनी स्वरेगुं दुर्वभूतानां तेनोपै गन्धे पृथिवीमावाहयामि श्रिये जातश्रिय आनिर्याय श्रियं वयोजलतुभ्यो ददाति श्रियं वसानां रत्वमाजन्भवन्ति सत्यासमिदामि तद्रौ हरित्रायां श्रियमावाहयामि आवाहित देवताभ्यो नमः इदमासनं पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि आवाहित देवताभ्यो नमः चन्दनालेपयामि पुष्पाणि समर्पयामि धूपमाग्रापयामि धूपमाग्रापयामि दीपं दर्शयामि दीपं दर्शयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि फलोपहारं निवेदयामि पानीयं समर्पयामि ताम्बूलं समर्पयामि कर्पूरनीराजनं दर्शयामि सर्वोपचारान् समर्पयामि
शीर्षा पुरुषः सहस्राक्षः सहस्रपाद स भूमिं विश्वतो वृत्वा अत्यधिष्ठद्दशाङ्गुलम् पुरुष एवेदकं सर्वं यद्भूतं यच्च भव्यम् उदामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा अतो जायागश्च पुरुषः पादो स विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादो भवते पुरुषः पादो सेह भवात् पुनः ततो विश्वं व्यक्रामत् सा जनारचने अभि तस्मात् विराडजायत विराजो अधिपुरुषः स जातो अत्यरिच्यत अस्याद्भूमिमतो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्म इद्मश्चरद्धभिः सप्तास्यासन्परिधयः त्रिसप्तसमिधः कृताः देवाय यज्ञन्तन्वानाः अबध्नन् पुरुषं वसुं तञ्यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यार्षयस्य ये तस्माद्यज्ञात् सर्वहुतः संभृतं मृषदाज्यम् अशोकस्त्रागश्चक्रे वायव्यान् आरण्यान् ग्राम्यास्य ये तस्माद्यज्ञात् सर्वहुतः ऋचः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्मात् यजस्तस्मादजायत तस्मादस्व अजायन्त एके च भजाततः गावो हजज्ञिरे तस्मात् जाता अजावयः यत्पुरुषं व्यदधुः कदिधा व्यकल्पयन् मुखं किमस्य को बाहु काहुरुपादा उच्यते ब्राह्मणस्य मुखमासीत् बाहुराजन्यकृतः ऊरोदधस्य यद्वैश्यः अभ्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षो सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणात् वायुरजायत नाभ्यासीदन्तरिक्षं शेष्णाद्यौ समवर्तत अभ्यां भूमि
लोकागम् अकल्पयन् वेदाहमेदम् पुरुषम् महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विदित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता पुरस्ताद्यमुदा जहार चक्रप्रविद्वान् हृदितस्तदस्रः तमेवं विद्वानमृत इह भवति नान्यपन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सजन्ते यत्र पूर्वे साध्या सन्ति देवाः अद्भ्यः सम्भूतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तदाधि तस्य त्वष्टाभिदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृत इह भवति नान्यपन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मणे ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वेवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे ह्रीश्चते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनो यातम् इष्टं मनीषाणा अमं मनीषाणा सर्वं मनीषाणा ॐ सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वनारायणं देवमक्षरं परमं प्रभुं विश्वतः परमं नित्यं विश्वनारायणं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्याश्वरगं शाश्वतगं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं
नारायण परं ब्रह्म नारायण परः नारायण परो ज्योतिरात्मा नारायण परः यच्चगिद्यज्जगद्यस्मिन् दृश्यते श्रूयते पिबा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्तं विश्वशम्भुवम् आत्मघोषप्रदेहाशकं हृदयं चाप्यधोमुखम् अतो निष्ट्याविदस्य नाभ्यामुपरितिष्ठति हृदयं तद्विजानीयाद्विश्वस्य यतनं महत् सन्ततगं शिलाभिस्तुलं भत्याकोशसन्निभम् तस्यान्ते सुषिरगं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वदामुखाः सोऽग्रभुग्भिभजन् तिष्ठन्नाहारमजरखविः सन्तापयते सन्देहमापादतलमस्तकम् तस्य मध्ये वह्निशिखा अनीयोऽध्यवस्थितः नीरतो यदमध्यस्त्वाद्विद्युल्लेखे वभास्वरा नीवारशोकवदन्वेपीदाभास्य तनोपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्मा शिवस्येन्द्रसोऽक्षरः परमस्वराट् हृदगं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेदं विरूपाक्षं विश्वरूपाय वै नमः ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोर्नुकं वीर्याणि प्रवोचं यः पार्थिवानि विममे रजागं धियो अस्कभाय दत्तरगं सधस्तं विचक्रमाणस्त्रेधोरुगायो विष्णोरराडमसि विष्णो पृष्ठमसि विष्णो स्नप्त्रे सो विष्णो सूरसि विष्णो ध्रुवमसि वैष्णवमसि विष्णवे तदस्य प्रियमभिबाधो अस्याम् नरो यत्र देवयवो मदन्ति क्रमस्य सहि बन्धुरित्था विष्णो पदे परमे मध्वोत्साह प्रदद्विष्णुस्तवते वीर्याय
मृगानभीमः कुचरगिरिष्ठाः यस्योरुषत्रिषविक्रमणेषु अधिक्षियन्ति भुवनानि विश्वा परोमात्रया तनुवावृधान न देमहि त्वमन्वस्नुवन्ति उभे ते विद्मरजसि पृथिव्या विष्णो देवत्वम् परमस्य वित्से विचक्रमे पृथिवीमेष एता क्षेत्राय विष्णुर्मनुवेदशस्यन् ध्रुवादो अस्य क्षीरयो जनासः उरक्षिदिगं सुजनिमाजकार त्रिदेव पृथिवीमेष एताम् विचक्रमे सदच्च सम्महित्वा प्रविष्टुरस्तु तव हस्तवीयान् त्वेषग्यस्य स्थविरस्य नाम अतो देवा अवन्तु नो यतो विष्णुर्विचक्रमे पृथिव्या सप्तधाभिः इदं विष्णुर्विचक्रमे त्रेधानि दधे पदम् समूढमस्य भागं सुरे त्रीणि पदानि यशसा ज्वलन्ति श्रियं लोके देवजुष्टमुदाराम् तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्य त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽबिल्वः तस्य फलानि तपसानुदन्तु मायान्तराजाश्च भाष्य अलक्ष्मी उपैतु मां देवसः कीर्ते समनिना सह प्रादर्भूतास्मिराशेषे कीर्तिमध्यं ददातु मे क्षुप्पिपासामलज्येष्ठामलक्ष्मी नासयाम्यहम् अभूतिमसमृद्धिञ्च सर्वान् निर्नद मे गृहात् गान्धद्वारान् दुरादर्शान् नित्यपुष्टान् करीषिणी ईश्वरी सर्वभूतानां त्वामिहो बह्वये श्रियम् मनसः कस्त्रिजन्तु स्निग्धानि जिक्रीतवस मे गृहे निचदेवी मातरं श्रियं वादय मे कुले आर्द्राय करिणी यष्टि पिङ्गलां पद्ममालिनी चन्द्रां हिरण्मयी लक्ष्मीं जातवेदो महावः आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनी सूर्यां हिरण्मयी लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनी
विन्देयं पुरुषानहम् पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलाय दाक्षी विश्वप्रिये विष्णुमनोनुकूले तत्पादपद्मं मयि सन्निधत्स्व श्रियै जातश्रिय आनिरीयाय श्रियं वयो जनिद्रभ्यो दधाति श्रियं वसाना अमृतत्वमायन् भवन्ति सद्या साविता विदध्रो श्रिय एवैनं दच्छ्रियामा दधाति सन्ततमृजा वषट्कृत्यं सन्धत्यै सन्धीयते प्रजया पशुभिः एवं वेद ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्
सहस्रशीर्षः पुरुषः सहस्राक्ष सहस्रपाद स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदं सर्वं यद्भूतं यच्च भव्यम् उदामृतत्वस्येषाणः यतन्नेनाधिरोहति एतावानस्य महिमा अतो ज्यायागुश्च पुरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वोदयेत् पुरुषः पादोऽस्येहाभवात् पुनः ततो विश्वं व्यक्रामते शासनानशने अभि तस्माद् विराट जायत विराजो अधिपुरुषः स जातो अत्यरिच्छद पश्चात् भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्मयद्मशरद्धविः सप्तास्यासन्वरिधज त्रिसप्तसमिधः कृताः देवाय यज्ञं तन्वानाः अबध्नन् पुरुषं वसुं तयज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यार्षयश्च ये तस्माद् यज्ञात् सर्वभूतः सम्भृतं मृषदाज्यम् वसोगस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये अनन्तरायाय सर्वसोमोतिरात्रोत्तममहद्भवति सर्वस्याप्त्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं जयति हरिः